साम्राट् अशोकः। पितुः आज्ञानुसारम् अशोकः उज्जयिन्या राजप्रतिनिधिः सन् उत्तमरीत्या राज्यपरिपालनं कुर्वन् आसीत्। राजधान्यां पाटलिपुत्रे वृद्धस्य बिन्दुसारस्य स्थितिः चिन्ताजनका अभवत्। अतः तक्षशिलायां विद्यमानः सुषेणः उज्जयिन्यां विद्यमानः अशोकः च आह्वातव्यौ इति प्रधानमन्त्री सेनाधिपतिः राजपुरोहितः च मिलित्वा चिन्तितवन्तः। सुषेणस्य प्रयाणे विघ्नं जनयितुम् अशोकस्य श्यालः यशः नर्तक्यौ तक्षशिलां प्रति प्रेषितवान्। तदनन्तरं मृगयार्थं वनं गतः अशोकः सायं प्रासादं प्रत्यागत्य मृगयया बहु श्रान्तः जातः अस्मि इति पत्नीम् उक्तवान्। तदा विदिशा उक्तवती, आर्यपुत्र, अधुना भवतः केवलं शरीरकी श्रान्तिः अस्ति। प्राणिनां पक्षिणां च मारणेन भवता अनुभविष्यमाणायाः मानसिकवेदनायाः प्रतीक्षायाम् अहम् अस्मि इति। तदा अशोकः उक्तवान्, देवी, किम् एवं वदति भवती? राज्यव्यवहारे मग्नस्य मम मनसः सन्तोषः मृगयायाः ऋते अन्येन केन वा लभ्यते? अहं मांसार्थं तु प्राणिनः न मारयामि इति। प्राणिनां हननेनैव भवतः सन्तोषः भवति इति तस्य तात्पर्यं खलु। स्वसन्तोषार्थम् अन्येषां पीडनं हननं च महते पापाय। भवान् तादृशं पापं न आचरेत् इति मम अपेक्षा इति उक्तवती विदिशा। अद्य अहम् एकं महाव्याघ्रं कञ्चित् तरक्षुं च मारितवान्। तादृशानां क्रूरमृगाणां मारणेन अनेके साधुप्राणिनः रक्षिताः भवन्ति खलु। अतः मम कार्यं पापदायकम् इति अहं न भावयामि इति उक्तवान् अशोकः। अशोकस्य वचनं सर्वं सहनया श्रुत्वा विदिशा, प्रभो, भवतः चिन्तनं युक्तमेव, किन्तु भवान् जानीयात् एव यत् क्रूरप्राणिनः अपि कदापि स्वसन्तोषार्थम् अन्यान् प्राणिनः न मारयन्ति, अपि तु स्वस्य उदरस्य पूरणार्थम् एव इति। प्राणिनः तु युक्तायुक्ततां धर्माधर्मं वा न जानन्ति। अतः ते अन्यप्राणिनः मारयन्ति यत् तत्तु सहजमेव। यतः जीवनार्थं तेषाम् आहारः आवश्यकः एव। मनुष्यः तु जीवितुं बहून् मार्गान् जानाति। अतः विवेकी पुरुषः एतादृशानि कार्याणि न कुर्यात् इति शान्ततया उक्तवती। पत्नीं प्रतिवक्तुम् अशक्तः अशोकः केवलं मन्दहासं प्रदर्शितवान्। तदा कश्चित् परिचारकः आगत्य अशोकं प्रणम्य, वाराणसीतः कश्चित् दैवज्ञः आगतः अस्ति। भवतः दर्शनाकाङ्क्षी सः स्वागतप्रकोष्ठे उपविष्टः अस्ति इति उक्तवान्। दैवज्ञः कश्चित् उपस्थितः अस्ति इति आश्चर्येण पृष्टवती विदिशा। आम्, अहं भवतीं वक्तुम् एव विस्मृतवान् आसम्। सः दैवज्ञः न केवलं भविष्यत्कथनेन निपुणः, अपि तु भविष्ये यत् साधनीयं तदर्थं सुलभं मार्गम् अपि सूचयति स्म। महाकालस्य दर्शनार्थं सः आगतः अस्ति इति नगरस्य प्रसिद्धः वणिक् ललितदत्तः मां सूचितवान् आसीत्। अतः अहम् एव तम् आहूतवान् अस्मि इति वदन् अशोकः ततः बहिः गतवान्। आगतम् अशोकं दृष्ट्वा दैवज्ञः ललितदत्तः च उत्थितवन्तौ। दैवज्ञः दीर्घं काषायवर्णीयम् आप्रपदीनं धृत्वा ललाटे बृहत् कुङ्कुमस्य तिलकं धृतवान् आसीत्। यदा अशोकः उपविष्टः तदा दैवज्ञः कमपि मन्त्रं जपित्वा दक्षिणहस्तं प्रसारयतु इति अशोकम् उक्तवान्। किञ्चित् कालं तस्य हस्तस्य रेखाः दृष्ट्वा पुनश्च नेत्रे निमील्य किञ्चित् समयानन्तरं नेत्रोद्घाटनं कृत्वा भवतः शुभसमयः सन्निहितः अस्ति इति हसन् उक्तवान्। किं निमित्तः शुभसमयः
इति पृष्टवान् अशोकः। स्वस्य स्वतन्त्रतां प्रकटयितुम् इति उक्तवान् दैवज्ञः। कस्मात् स्वतन्त्रता मम इति आश्चर्येण पृष्टवान् अशोकः। भवता अवन्तीदेशस्य राजत्वं प्राप्तुं समयः सन्निहितः अस्ति। अवन्तीदेशः स्वतन्त्रः इति उद्घोष्य भवान् स्वयं पट्टाभिषिक्तः भवितुम् अर्हति इति उक्तवान् दैवज्ञः। तेन मगधाधिपतेः मम पितुः विरोधः कृतः भविष्यति। सः विद्रोहः एव भविष्यति खलु इति उक्तवान् अशोकः। राजपदं प्राप्तुं विद्रोहात् ऋते अन्यः मार्गः नास्ति। अतः तस्य अनुसरणं न दोषाय। पाटलीपुत्रे भवतः पितुः स्थितिः चिन्ताजनिका अस्ति अपि। युवराजः सुषेणः राज्ञः उत्तराधिकारी भवेत् इति सर्वे निर्णीतवन्तः सन्ति इति उक्तवान् दैवज्ञः। मम पितुः स्थितिः चिन्ताजनिका अस्ति किम् इति चिन्तामिश्रितेन स्वरेण पृष्टवान् अशोकः। सत्यमेव। अतः भवता अधुना पाटलीपुत्रं प्रति न गन्तव्यम्। भवान् तत्र गच्छति चेत् भवतः प्राणाः रक्षिताः न भविष्यन्ति। एकवर्षपर्यन्तम् उज्जयिनीतः अन्यत्र गमनं भवतः क्षेमकरं न भविष्यति इति उक्तवान् दैवज्ञः। तावता पार्श्वतः कश्चन शब्दः श्रुतः। वातायनात् कश्चित् अन्तः अपावेक्षमाणः इव दृष्टः। अनुक्षणम् अशोकस्य मुखं कोपेन रक्तं जातम्। परम् अन्तः प्रविष्टवन्तं यशं दृष्ट्वा प्रसन्नः सः आगच्छतु मित्र आगच्छतु। वातायनतः अपावेक्षरूपं साहसकार्यं कः वा कृतवान् इति चिन्तयन् आसम् इति हसन् उक्तवान्। तर्हि आवां गच्छावः इति उक्तवान् ललितदत्तः अशोकं पश्यन्। एकं पदम् अपि अग्रे न गन्तव्यम् इति उक्तवान् यशः स्वकोशात् खड्गम् आकर्षन्। युवराजस्य पुरतः एव तस्य अतिथीनाम् एतादृशम् आतिथ्यं किम् इति खेदेन पृष्टवान् दैवज्ञः। एतस्मात् भिन्नं कीदृशं वा आतिथ्यं कर्तुं शक्यते शत्रोः गूढचरस्य इति वदन् दैवज्ञस्य हस्तं दृढतया गृहीत्वा, भोः शिखरसेन, अहं कः इति भवान् न जानीयात्, परं भवान् कः इति अहं सम्यक् जानामि। पाटलीपुत्रे सुषेणस्य अनुजैः सह अटन्तं भवन्तम् अहं दृष्टवान् अस्मि इति उक्तवान् यशः। तच्छ्रुतवतः दैवज्ञस्य मुखं म्लानं जातम्। ललितदत्तस्य तु शरीरे भयेन कम्पमानम् अपि आरब्धम्। कः तत्र इति वदन् यदा यशः करताडनं कृतवान् तदा अनुक्षणं द्वौ रक्षकौ तत्र आगतौ। एतयोः दुष्टयोः हस्तपादबन्धनपूर्वकं कारागृहे स्थापनार्थं भवतः अनुमतिं प्रार्थये इति यशः अशोकम् उक्तवान्। अशोकः अङ्गीकारपुरस्सरं शिरः चालितवान्। रक्षकौ तौ द्वौ अपि बद्ध्वा नीतवन्तौ। पाटलीपुत्रे राज्ञः स्थितिः बहु शोचनीया जाता अस्ति। भवान् पाटलीपुत्रं यथा नागच्छेत् तथा करणम् एव एतयोः दुष्टयोः योजना आसीत्। राज्ञः मरणानन्तरं भवान् राजा न भवेत् इत्येव तेषां चिन्तनम्। भवतः सहोदराः केऽपि भवतः पक्षे न सन्ति। ते सर्वे भवते असूयन्ति। यदि भवान् अवन्तीप्रदेशस्य राजा भवेत् तर्हि मगधसिंहासने भवतः दृष्टिः न भवेत् इति तेषां मूर्खाणां चिन्तनम्। अयं शिखरसेनः पाटलीपुत्रे सुषेणस्य प्रतिनिधिः सन् वसन् सर्वाः वार्ताः तक्षशिलां प्रापयति स्म इति उद्वेगेन उक्तवान् यशः। पश्चात् यशः पाटलीपुत्रे अशोकस्य मातापितृभ्यां सह आत्मना कृतं सम्भाषणं राज्ञः अनारोग्यकारणेन राजधान्यां राजकीयव्यवहारे जातान् परिणामान् च विस्तरेण अशोकं निवेदितवान्। अपि च मित्र, भवता अनुक्षणम् एव पाटलीपुत्रं प्रति प्रस्थातव्यम्। मगधसाम्राज्यस्य
प्रजानां च हितं चिन्तयन्तः सेनाधिपतिः प्रधानमन्त्री राजपुरोहितः च भवान् एव राज्ञः उत्तराधिकारित्वेन नियोजनीयः इति चिन्तितवन्तः सन्ति। स्वार्थिनः केचन अधिकारिणः स्वलाभार्थं सुषेणं राजानं कर्तुं प्रयतमानाः सन्ति, किन्तु यः पाटलीपुत्रं प्रथमं प्राप्नोति तस्य एव राजा भवितुम् अधिकाः अवकाशाः सन्ति इति पुनश्च उक्तवान् यशः। यशस्य वचनं श्रुत्वा अशोकः गम्भीरः अभवत्। मौनेन उपविष्टस्य तस्य मनसि विभिन्नाः विचाराः आगताः। तदा तत्र आगता विदिशा यशं दृष्ट्वा अहो अग्रज, नमस्काराः। भवान् कदा आगतः पाटलीपुत्रात्? भवतः आगमनस्य वार्ताम् अहं न ज्ञातवती एव खलु इति उक्तवती सन्तोषेण मन्दहासं प्रदर्शयन्ती। अनुजे, इदानीम् एव आगतः अस्मि इति उत्तरं दत्तवान् यशः। तदा विदिशा अशोकम् उद्दिश्य, देव, पाटलीपुत्रतः आगतौ द्वौ दूतौ भवतः दर्शनं प्रतीक्षमाणौ स्तः इति उक्तवती। तदा अपि अशोकः किमपि न उक्तवान्, किन्तु यशः एव अनुक्षणम् उक्तवान्, महान् सन्तोषः, तौ दूतौ कां वार्ताम् आनीतवन्तौ स्तः इति अहं जानामि। युवराजेन अनुक्षणम् एव पाटलीपुत्रं प्रति प्रस्थातव्यम् इति वार्ता आनीता अस्ति ताभ्याम्। तक्षशिलास्थं सुषेणं प्रति अपि तादृशी एव वार्ता प्रेषिता अस्ति इति। युवराजेन इदानीम् एव किमर्थं प्रस्थातव्यम् इति पृष्टवती विदिशा। मरणशय्यायां विद्यमानस्य पितुः समीपे पुत्रेण भवितव्यमेव खलु। राजकीयदृष्ट्या अपि चिन्तनीयम् अस्माभिः। सुषेणः यथा राज्याधिकारं न स्वायत्तीकुर्यात् तथा कर्तुम् अपि अशोकेन अवश्यं राजधान्याम् अधुना भवितव्यम् इति उक्तवान् यशः। ज्येष्ठपुत्रेण राज्यं प्राप्यते चेत् तत् न्यायसम्मतम् एव खलु इति पृष्टवती विदिशा सहजतया। आम्, निश्चयेन, परं यदि सुषेणः राजा स्यात् तर्हि प्रजाभ्यः द्रोहः कृतः भवेत्। प्रजाद्रोहः सर्वथा अनुचितः। ततः अपि अनुजस्य राज्यप्राप्तिः एव श्रेयस्करी खलु इति उक्तवान् यशः। यशस्य उत्तरं श्रुत्वा विदिशा किमपि वचनं न उक्तवती। तदा यशः अशोकं त्वरयन्, मित्र, भवता अधुना एव पाटलीपुत्रं प्रति प्रस्थातव्यम्। किञ्चिदपि विलम्बः न करणीयः। अस्माकम् अर्धसैन्यम् अत्रैव भवतु। अवशिष्टम् अर्धसैन्यं भवता सह आगमिष्यति इति उक्तवान् सर्वं निर्णीतवान् इव। तदा अर्धरात्रसमयः आसीत्। एकस्मिन् विशाले प्रकोष्ठे कौशेयतल्पस्य उपरि उपविश्य ग्रीक् सुन्दर्याः नृत्यं पश्यन् सुषेणः अकस्मात् तत्र आगते नर्तक्यौ पश्यन्, भवत्यौ कथम् अत्र आगते इति आश्चर्येण पृष्टवान्। भवता दत्तायाः राजमुद्रिकायाः साहाय्येन इति हसन्त्यौ उक्तवत्यौ ते नर्तक्यौ। स्वीकृतं कार्यं पूरयितुम् अशक्ते अशोकेन बद्धे भवत्यौ पश्चात् तस्य पत्न्याः परिचारिकारूपेण कार्यं कुर्वत्यौ स्तः इति वार्ताम् अहं गूढचराणां द्वारा ज्ञातवान् अस्मि। तत् सत्यमेव खलु इति पृष्टवान् सुषेणः। प्रभो, भवता उक्तं सर्वम् अक्षरशः सत्यम् एव, किन्तु आवयोः उद्देश्यः अन्यः एव आसीत्। भवता दत्तं कार्यं समाप्य एव आगन्तव्यम् इति निश्चित्य आवाम् अद्यपर्यन्तं तत्रैव स्थितवत्यौ इति उक्तवत्यौ नर्तक्यौ। तत् कथम् इति पृच्छन् प्रश्नार्थकदृष्ट्या ते दृष्टवान् सुषेणः। तदा नर्तक्यौ ग्रीक् सुन्दरीं पश्यन्त्यौ मौनेन स्थितवत्यौ। सुषेणस्य संज्ञानुसारं ग्रीक् सुन्दरी ततः निर्गतवती। इदानीं वदताम्, किं भवत्यौ तं नीचं मारितवत्यौ इति पृष्टवान् सुषेणः।
पारितोषिकस्य दानं यत् भवता प्रतिज्ञातम् आसीत् तत् भवान् न विस्मृतवान् खलु? प्रथमं तस्मिन् विषये वदतु इति उक्तवत्यौ नर्तक्यौ। तत् कथं वा विस्मरामि? पूर्वं यावत् प्रतिज्ञाम् आसीत् ततोऽपि द्विगुणितं धनं दापयिष्यामि मगधसिंहासनारोहणस्य समनन्तरम् एव। प्रथमं तं दासीपुत्रं भवत्यौ कथं मारितवत्यौ इति उच्यतां तावत् इति उक्तवान् सुषेणः अतिशयेन सन्तोषेण। तस्य आहारे एकं विशिष्टम् औषधं योजयित्वा दत्तवत्यौ आवाम्। तेन सः अधुना पार्श्ववायुपीडितः सन् शय्याम् आश्रितवान् अस्ति इति उक्तवत्यौ नर्तक्यौ। किमर्थं भवत्यौ किञ्चित् अधिकमेव विषम् आहारे योजयित्वा तं न मारितवत्यौ? तेन मम शत्रोः समूलनाशः वा अभविष्यत् इति किञ्चित् असमाधानेन उक्तवान् सुषेणः। यदि तथा कृतं स्यात् तर्हि पुनश्च आवयोः बन्धनम् अभविष्यत्। इदानीं तु अस्मान् कोऽपि न शङ्कते। अस्माकं कार्यमपि सिद्धम्। सः उत्थाय शय्यायाम् एव उपवेष्टुम् अपि न शक्नोति। एवं स्थिते सिंहासनारोपणस्य का कथा इति उक्तवत्यौ नर्तक्यौ। अहो, बहु चतुरतया कार्यं साधितवत्यौ स्तः भवत्यौ इति वदन् आनन्दातिशयेन स्वकण्ठे विद्यमानं रत्नहारं ताभ्यां दत्तवान् सुषेणः। तावती काले द्वारे कश्चन शब्दः श्रुतः। तस्यां दिशि पश्यन् आगम्यताम् इति उक्तवान् सुषेणः। सुषेणस्य प्रधानः अङ्गरक्षकः अन्तः आगत्य प्रभो, पाटलीपुत्रतः द्वौ दूतौ आगतौ स्तः। तौ अनुक्षणं भवन्तं द्रष्टुम् इच्छतः इति उक्तवान्। तौ प्रवेशयतु इति अनुमतिं दत्तवान् सुषेणः। दूतौ अन्तः आगत्य सुषेणं नमस्कृत्य तस्मै पत्रद्वयं दत्तवन्तौ। प्रथमं पत्रं प्रधानमन्त्रिणा सेनाधिपतिना च प्रेषितम् आसीत्। राज्ञः परिस्थितिः शोचनीया अस्ति, अतः अनुक्षणं प्रस्थाय राजधानीं प्रति आगन्तव्यम् इति तस्मिन् पत्रे लिखितम् आसीत्। द्वितीयं पत्रं तस्य मात्रा प्रेषितम् आसीत्। अशोकः भवतः आगमनात् पूर्वमेव आगत्य राज्यार्थं सङ्घर्षं कुर्यात् इति वार्ता मया श्रुता अस्ति। अतः भवता अनुक्षणं प्रस्थाय राजधानीं प्रति आगन्तव्यम्। विलम्बः सर्वथा न करणीयः इति तस्य पत्रस्य सारः आसीत्। पत्रद्वयस्य अपि सन्देशं लाघवेन भावयन् सुषेणः नर्तक्यौ उद्दिश्य भवत्यौ अशोकस्य कीदृशीं स्थितिम् आनीतवत्यौ स्तः इति मम माता न जानाति। वराकी सा विना कारणं बहु भयम् अनुभवन्ती अस्ति इति उक्त्वा उच्चैः हसितवान्। पश्चात् अङ्गरक्षकम् उद्दिश्य अस्माभिः त्वरा करणीया नास्ति। श्वः मां द्रष्टुं कश्चित् ग्रीक् वणिक् आगच्छन् अस्ति। तस्मै तक्षशिलां वाणिज्यार्थम् अनुमतिं दास्यामि। तदर्थं सः मह्यम् एकम् अमूल्यं महान्तं रत्नहारं दास्यति उपायनरूपेण इति उक्तवान्। अनुवर्तते।